58th Sarga from Sloka 101 to 126. Tachutva karunam vakyam krodho mam abhyavartata uttaram chamaya drishtam karyaseshamanantaram tato vardhakamekayaha tada parvata sannibaha युद्धकाङ्क्षीवनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तत्रस्तमृगद्विजं प्रतियुद्धानिरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः तासमभ्यागता विक्षिप्रं रावणाय च चक्षिरे राजन्वन्नमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबल दुर्बुद्धेः तस्य राजेन्द्र तव विप्रियकारिणः वदमाज्ञापय क्षिप्रं यथासौ विलयं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा वृषदुर्जयाः राक्षसा किङ्करा नाम रावणस्य मनोनुगाः तेषाम् 80,000 शूलमुद्गरपाणिना मया तस्मिन् वनोद्देशे परिघेन निषूदितं तेषां तु हतशेषाये ते गत्वा लघुविक्रमाः निहतं च महत्सैन्यं रावणाय च चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमम् तत्रस्तान् राक्षसान् हत्वा 100 स्तम्भेन वै पुनः ललामभूतो लङ्कायाः स वै विध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालिनम् आदिशत् राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं रणकोविदं परिघेनातिघोरेण सूदयामि सहानुगं तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नान् प्रेषयामास रावणः परिघेनैव तान् सर्वान् नयामि यमसादनं मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगाच्छूरान् प्रेषयामास रावणः तानहं सहसैन्यान् वै सर्वानेवाभ्यसूदयम् ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिराक्षसैः सार्धं प्रेषयामास रावणः तं तु मन्दोदरी पुत्रं कुमारं व्रणपण्डितं सहसाखं समुत्क्रान्तं पादयोश्च गृहीतवान् चर्मासिनं शतगुणं भ्रामयित्वा व्यपेशयं तमक्षमागतं भग्नं निशम्य सदशाननः तत इन्द्रजितं नाम द्वितीयं रावणसुतं व्याधिदेशसुसंक्रुद्धः बलिनं युद्धदुर्मदं तच्चाप्यहं बलं सर्वं तञ्च राक्षसपुङ्गवं नष्टौजसं रणे कृत्वा परं हर्षमुपागमं महता हि महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव
सह वीरैर्मदोत्कटैः सोऽविषह्यं हि मा बुद्ध्वा स्वबलं चावमर्तितं भ्रामेणास्त्रेण स तु मां प्राबद्धाञ्चातिवेगितः रज्जुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा माम् उपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वधं तत्सर्वं च मया तत्र सीतार्थमिति जल्पितम् अस्याहं दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौरसः पुत्रो वानरो हनुमानहम् जानकीकान्तस्मरणं जय जय राम राम।